बाष्पमोदकानि। सामग्र्यः: एककंसपरिमितं घर्षितं नारिकेलम्, एककंसात् किञ्चित् न्यूनं कर्तितं गुडम्, एककंसपरिमितं तण्डुलचूर्णम्, एककंसपरिमितं जलम्, 2 चमसे घृतम्, 1 चमसपरिमितं खसतीलम्, अर्धचमसपरिमितं एलाचूर्णं, सुगन्धित्रिफलाखण्डाः च, चमसद्वयं दुग्धम् इति सामग्र्यः। एकस्मिन् भ्राष्ट्ये 1 चमसपरिमितं घृतं स्थापनीयम्। अनन्तरं खसतीलं योजयामः, किञ्चित् भर्जयामः। अनन्तरं नारिकेलं संस्थाप्य गुडं योजयामः। गुडनारिकेलस्य मिश्रणं किञ्चित् भर्जयामः, 5 निमिषाणि यावत् भर्जयामः। अनन्तरम् अग्निं निर्वापयामः, एलाचूर्णं च योजयामः। अस्माकं पूरणं सिद्धमस्ति। इदानीं वयं बाह्यावरणस्य सिद्धतां कुर्मः। एकस्मिन् भ्राष्ट्रे जलं, दुग्धं, घृतं च स्थापयामः। शरावं योजयित्वा सम्यक् क्वथितं कुर्मः। चालनीतः तण्डुलपिष्टं चालयामः। यदा जलं क्वथति तदा अग्निं सौम्यं कृत्वा जले पिष्टं योजयामः। सम्यक् मिश्रणं कृत्वा अग्निं निर्वापयामः। निमिषद्वयानन्तरम् उद्घाट्य पिष्टम् एकां बृहत् स्थाल्यां स्थापयामः। हस्तेन समीचीनं पटयामः। तस्य एकं गोलकं कृत्वा स्थापयामः। एकं कदलीपर्णं स्वीकृत्य तस्य खण्डान् कुर्मः। अङ्गुलीषु घृतलेपनं कुर्मः। पिष्टस्य एकं लघुगोलकं स्वीकुर्मः। तस्य कंसम् इव आकारं कुर्मः। पश्यन्तु कथं करणीयम् इति। लघुगोलकस्य प्रथमं कंसाकारः कुर्मः। अनन्तरं कंसस्य वलीकृत्य एतावत् आकारं दद्मः। कंसे पूरणं स्थापयामः। पर्याप्तं पूरणं स्थापयन्तु। पूरणं पर्याप्तं भवेत्। अनन्तरं सर्वाः वल्यः एकत्रिताः आनीय मोदकस्य आकारं दातव्यम्। पश्यन्तु, अस्माकं मोदकानि सिद्धानि। मोदकानाम् आकारं यदा भवति तदा तस्योपरि एकम् आर्द्रं वस्त्रं स्थापनीयम्। जलपूरितम् एकं बृहत् भाण्डं चूल्हे स्थापयामः। एकस्यां चालन्यां कदलीपर्णानि स्थापयामः। पर्णेषु सिद्धानि मोदकानि एकमेकं कृत्वा सम्यक् योजयामः। क्वथिते जले चालनी भाण्डस्य उपरि स्थापयामः। तस्य उपरि एकं शरावं योजयामः। इदानीं 10 निमिषाणि यावत् प्रतीक्षा करणीया इति मन्यन्ते। यदा मोदकानि पचामः तदा अथर्वशीर्षस्य पठनं करणीयम्। समयः अपि शीघ्रं गच्छति।
ओहो, मनोहरं सुगन्धं। मोदकानि सिद्धानि, किञ्चित् इतोपि प्रतीक्षामहे। यदा मोदकानि किञ्चित् शीतलानि जातानि तदा परिवेशयामः। घृतसहितं मोदकं घृतेन सह बहु रुचिकरमस्ति। निश्चयेन बाष्पमोदकानाम् आस्वादं स्वीकुर्वन्तु। धन्यवादः।